नमामि मंगलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायण समाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गा महाकाली ब्रह्म विष्णुदिवात्मिकां मामि भुवनेश्वरीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूततमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगडाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां लोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना वरदा भव। ओम मानोहिकंसेर्जातवेदो कामश्वं वरुषं जगते अविप्रदग्नागः श्रियामा परिपादय तं राजं च विराजं च भेत्रेर्याजनो गृहे लक्ष्मीराष्ट्रस्तयामुखे तयामास गोसृजामसि उल्लासपल्लविदपालित सप्तलोके निर्वाहकोरगितनेमि कटाक्षलीला श्रीरङ्गहर्म्यदलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमाश्रयामः। श्रीराज्यलक्ष्मी स्वरूपिणी महालक्ष्मी देवताभ्यो नमः। इमो कूष्माण्डबलिहो गृहाणा ओम फलिनेरया अबला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदास्तानमञ्जन्त्वगोहसः फलं मनोरथं पुत्रपौत्र प्रवर्धनम् यस्मात् तस्मात् प्रजानेन अदस्यान्तिं प्रयच्छ मे। ओम ममाग्ने परचो विहवेश्वस्तु वयन्त्वेन्धनस्तर्वभुषेम मह्यन्नमन्तां प्रदिशश्च दस्र द्रवन्देवो बृहस्पतिः द्रवन्द इंद्रश्च अग्निश्च राष्ट्रो धारयतां। అద్భుతమైన దృశ్యం ఆవిష్కరించబడుతోంది తెలంగాణ